He's not facing us. Yeah. Thank you. श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य शरणार्थिने जय जय श्री कृष्ण चैतन्य श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम राम हरे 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 कृष्णा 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 हरे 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 राम राम हरे हरे श्री श्री जगन्नाथ श्री श्री बलदेव श्रीमती सुभद्रा महारानी श्री चारण महाराज स्नान यात्रा महोत्सव की जय। So we will now chant Brahma Samhita. This goes right on. So it's there in ISKCON Desire Tree website. So if you have the words with you, you can follow along with me. Or if you know even better, you can chant along with me. Shri Shri Brahma Samhita. Yeah. Let's say just ISKCON Desire Tree. Or just Vedabase, any Vedabase. Yeah, Vedabase is also followed. Ishvara Parama Krishna Satchidananda Vigraha Anade Radhe Govinda Sarva Karana Karanam Chintamani Prakara Satma Sukalpa Vriksha Laksha Vriteshu Surabhira Vipalayantam Lakshmi Sahasra Satasambrama Sevyamanam Govindamadi Purusham Tamaham Bhajami Venum Kavantam Aravinda Dalayakaksham Paramavatam Savasitam Buddha Sundarangam Kandarbakoti Kamaniya Vishesha Shobham Govindamadi Purusham Tamaham Bhajami Alola Chandra Kalasadvana Malya Vamshi Ratnangadam Pranaya Keli Kala Vilasam Shyamam Tribhangalalitam Niyata Prakasham Govindamadi Purusham Tamaham Bhajami Angani Yasya Sakalendriya Vritti Manti Pashyanti Kalayanti
अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नमयोमनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि हन्तास्तु कोटिशतवत्सरसम्प्रगम्यो वायो रथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदचिन्त्यविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्चक्रिरस्ति जगदण्डतया तदन्ता अनन्तान्तरस्थपरमाणुजयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभवितादियो मनुजस्तथैव सम्प्राप्य रूपमहिमासनज्ञानभूषः सूत्रैरमेव निगमः प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसत्प्रतिभाविताभिः ताभिर्यगेव निजरूपतया कलाभिः गोलोकगेव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानि यमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णः स्वयं समभवत्परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटि विभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मकया मनस्सु यः प्राणिनां प्रतिफलं उपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि जगाम्नि तले च तस्य देवी महेश हरिधामसुतेषु तेषु ते ते प्रभावनिश्चयविहिताय च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिः प्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सो गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकारविशेषयोगात् सञ्जायते न हि ततः पृथगस्ति हेतोः यः सम्भुतम् अपि ततः समुपैति कार्यात् गोविन्दमादिपुरुषं
दशान्तरम् अभ्युपेत्य दीपायते विविधहेतु समानधर्मा यस्तादृगेव हि च विष्णुतयः विभाति पुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगा निद्राम् अनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कदाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथाश्मशकलेषु निजेषु तेजः स्वीयं धियत्प्रकटयत्यधियं च तत्त्वदग्रः ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिदाय कुम्भो वन्दे प्रणामसमयेश गणाधिराजाः विघ्नं विहन्तु बलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि हर्येर्मही गगनम् अम्बुमरुदिश्च जश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद् भवन्ति विभवन्ति विशन्ति यं गोविन्दमादिपुरुषं तमहं भजामि गोविन्दमादिपुरुषं तमहं भजामि स्वस्त्वेन्द्रगोपमधविन्द्रमहो स्वधर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजं गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजः प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियः कान्तः कान्तः परमपुरुषकल्पतरवो द्रुमा भूमेश्चिन्तामणिगणमहितोऽयम् अमृतम् कथागानं नाट्यं गमनम् अपि वंशि प्रियसखी चिदानन्दं ज्योतिः परममपि तद्दसद्वम् अपि च स यत्र क्षीराभिक्ष्रवती सुरभिभ्यश्च सुमोहान् निमेषार्धभ्यो वा व्रजति नो हि यत्रापि समयः भजे श्वेतद्वीपं तमहं इह गोलोकमिति यं विदन्तस्तेषन्तक्षितिविरलचरये कतिपये हरे कृष्णा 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 हरे हरे
Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. You have it? Here. Come. Come. Hare Krishna, Hare Krishna, Krishna Hare Krishna,
Hare
Hare
Rama
Prabhupada,